ॐ शं शनिश्चराय नमः शनिवारविशेष मधे शनिपीडानिवारणासा शनिस्तोत्र पाठ चला श्रवण करूया नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोणे तव नमः नमो दीर्घाय शुष्पाय कालदंश नमस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमूक नमस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करेभयदाय च अधो दुष्टे नमस्तेस्तु संवर्तक नमस्तु ते नमो मन्दगते तुभ्यं निशिशाय नमस्तु ते तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं शुधार्ताय न च वै नमः ज्ञानचक्षुर्नमस्ते स्तु तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः प्रसाद कुरु मे सौरे वारदो भवभास्करे एवं स्तुतः सदा महाबलः प्रसन्नो यदि मे स्वरे वरं देहि ममसितम् अद्य प्रभृतिपिङ्गाक्ष पीडादेय न कस्यचित्